श्रीगुरुभ्यो नमः। हरिः ओम। श्रीमते रामानुजाय नमः। श्रीरामानुजाचार्य विरचिता श्रीरङ्गगद्यम्। ॐ चिदचित्परतत्त्वानां तत्त्वयाथार्थ्यवेदिने रामानुजाय मुनये नमो मम गरीयसे। ॐ स्वाधीनत्रिविधचेतनाचेतनस्वरूपस्थितिप्रवृत्तिभेदम् क्लेशकर्माद्यशेषदोषा संस्पृष्टम् स्वाभाविकानवधिकातिशयज्ञानबलैश्वर्यवीर्यशक्तितेजःसौशील्यवात्सल्यमार्दवार्जव सौहार्दसाम्यकारुण्यमाधुर्यगाम्भीर्य औदार्य चातुर्यस्थैर्यधैर्यशौर्यपराक्रम सत्यकाम सत्यसङ्कल्पकृतित्वकृतज्ञतादि असङ्ख्येयकल्याणगुणगणोगमहार्णवम् परब्रह्मभूतं पुरुषोत्तमं श्रीरङ्गशायिनम् अस्मत्स्वामिनं प्रबुद्धनित्यनियाम्य नित्यदास्यैकरसात्मस्वभावोऽहम् तदेकानुभवः तदेकप्रियः परिपूर्णं भगवन्तं विशदतमानुभवेन निरन्तरमनुभूय तदनुभवजनित अनवधिकातिशयप्रीतिकारित अशेषावस्थोचिताशेषशेषतैकरतिरूपनित्यकिङ्करो भवानी स्वात्मनित्यनियाम्य नित्यदास्यैकरसात्मस्वभावानुसन्धानपूर्वक भगवदनवधिकातिशयस्वाम्याध्यखिलगुणगणानु भवजनित अनवधिकातिशयप्रीतिकारित अशेषावस्थोचिताशेषशेषतैकरतिरूप नित्यकैङ्कर्यप्राप्त्युपाय भक्ति तदुपाय सम्यग्ज्ञान तदुपाय समीचीनक्रिया तदनुगुण सात्विकता आस्तिक्यादि समत्तात्मगुणविहीनः दुरत्तरानन्दतद्विपर्ययज्ञानक्रियानुगुण अनादिपापवासना महार्णवान्तनिर्मग्नः तिलतैलवद्दारुभन्निवतु दुर्विवेचत्रिगुणक्षणक्षरण स्वभावाचेतनप्रकृतिव्याप्तिरूपदुरत्यय भगवन्मायातिरोहितस्वप्रकाशः अनाद्यविद्यासञ्चितानन्त्याशक्यविसृञ्जनकर्मपाशप्रग्रथितः अनागतानन्दकालसमीक्षयाप्यदृष्टसन्तारोपायः निखिलजन्तुजातशरण्य श्रीमन्नारायण तव चरणारविन्दयुगलं शरणमहं प्रपद्ये। एवमवस्थितस्यापि अर्थित्वमात्रेण परमकारुणिको भगवान् स्वानुभव प्रीत्योपनीतैकान्तिकात्यन्तिकनित्यकैङ्कर्यकैकरतिरूप नित्यदास्यं दास्यतीति विश्वासपूर्वकं भगवन्तं नित्यकिङ्करतां प्रार्थये। तवानुभूतिसम्भूतप्रीतिकारितदासतां देहि मे कृपया नाथ न जाने गतिमन्यथा। सर्वावस्थोचिताशेषशेषतैकरतिस्तव भवेयं पुण्डरीकाक्ष त्वमेवैवं कुरुष्व माम्। एवं भूततद्वयाथात्म्यवबोधतदिच्चारहितस्यापि एतदुच्चारणमात्रावलम्बनेन उच्यमानार्थपरमार्थनिष्ठं मे मनः त्वं मे वाद्यैव कारय। अपारकरुणाम्बुधे अनालोचितविशेषाशेषलोकशरण्य प्रणतार्तिहर आश्रितवात्सल्यैकमहोददे अनवरतविदितनिखिलभूतजातयाथात्म्य अशेषचराचरभूत निखिलनियमननिरत अशेषशिजदिद्वस्तुशेषिभूत निखिलजगदाधार अखिलजगत्स्वामिन् अस्मत्स्वामिन् सत्यकाम सत्यसङ्कल्प सकलेतरविलक्षणा अर्थिकल्पका आपत्सका काकुत्स श्रीमन्नारायण पुरुषोत्तम श्रीरङ्गनाथ मम नाथ नमोऽस्तु ते। लक्ष्मीचरणलाक्षाङ्गसाक्षात् श्रीवत्सवक्षसे क्षेमङ्कराय सर्वेषां श्रीरङ्गेशाय मङ्गलम्। हरिः ओम्।